रक्षिता पायुरभ्यस्वस्तयेषां साङ्गं सायुधमाहनस्नेपत्र परिवार समेताहं ईशानमावाहयामि स्थापयामि पूजयामि देवताभ्यो नमः ध्यायामि ध्यानं समर्पयामि आवाहयामि रत्नसिंहासनं समर्पयामि श्रीकृष्णाय नमः ओं श्रीकृष्णपरब्रह्मणे नमः श्री अष्टदिक्पालदेवताभ्यो नमः तदस्य कण्डलाहं वर्णाय कुबेरविसाराय नमः वनस्पत्युपगर्भिकेनानागन्धेषुसंयुधाक्रे सर्वदेवानां धूपोऽयं प्रतिगृह्यतां इति नैवेद्यम् तदस्य मण्डलाष्टानदेवताभ्यो नमः इति कदलीफलादिनैवेद्यम् माध्यन्दिनादिव्याभिमुखोऽधियानः पंचपादकोपपादकात् प्रमुच्यते सर्ववेदपारायण पुण्यं लभते नारायण सायुज्यमवाप्नोति नारायण सायुज्यमवाप्नोति समर्पयामि आयने पुष्पम् आयत्महे वासुदेवाय धीमहि तन्नो विष्णुप्रचोदयात् समर्पयामि रामदुराधुषां नित्यपुष्टां गणेशणे ईश्वरीकं सर्वभूतानां त्वामिव पक्वये प्रियं चन्दनं समर्पयामि केशवाय नमः ॐ नारायणाय नमः ॐ माधवाय नमः ॐ गोविन्दाय नमः ॐ विष्णवे नमः ॐ मधुसूदनाय नमः ॐ त्रिविक्रमाय नमः ॐ वामनाय नमः ॐ श्रीधराय नमः ॐ ऋषिकेशाय नमः ॐ पद्मनाभाय नमः तदसंवत्सरं दीर्घमायुः पुरुषस्तेन्द्रिय आयुष्येवेन्द्रिये प्रतिष्ठति रोचनो रोचमानः शोभनः कल्याणः अलमेन मंगलपद्मावती समेत श्री वेंकटेश्वर स्वामी नवग्रह देवता यो वैता ब्रह्मणो वेद अमृतेनावृताम्बुरी तस्मै ब्रह्मज ब्रह्मज आयुः कीर्तिं प्रजां दधुः भागधेयेनैवैनं प्रणयति ब्राह्मणा ऋषेय उद्धरेत् ब्राह्मणो वै सर्वा देवताः सर्वाभिरेवैनं देवताभिरुद्धरति यावतीर्वे देवतास्ताः सर्वा वेदविधि ब्राह्मणे वसन्ति तस्मात् ब्राह्मणेभ्यो वेदविभ्यो दिवे दिवे नमस्कुर्यान्ना श्रीलङ्कीर्तये देता एव देवताः प्रीणाति पर्याप्य अनन्तरायाय सर्वस्तोमोतिरात्र उत्तममहर्भोरि सर्वस्याप्यै सर्वस्य जित्यै सर्वमेव तेनाप्नोति सर्वं जयति तदं जीव शरदो वर्धमान इत्यपि निगमो भवति ఇప్పటికీ 51 సంవత్సరాలుగా స్వామివారి కళ్యాణ మహోత్సవాలు నిర్విఘ్నంగా జరిగేటువంటి సందర్భంలో మరి ఈనాడు పెద్దల సమక్షంలో స్వామివారి కృపా కటాక్షంలో మనమంతా విలాపాకులతో చల్లగా వదలాలని ఆ స్వామివారి అనుగ్రహాన్ని సంపాదించాలని పద్మావతి సమేత శ్రీ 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 వెంకటేశ్వర స్వామి వారి